तान् सर्वान् प्रणम्य अहम् अभिराज राजेंद्र मिश्र महोदयानां ये खलु महान्तः सुकवयः सन्ति अस्मिन् काले अस्माकं काले तेषां कथानिका साहित्यं कथा इति दीर्घ कथा लघु कथा इत्यादि भेदेन बहुविधं वर्तते। इदं कथानिका साहित्यम अर्थात लघु कथा साहित्यम वर्तते तेषां तदाश्रित्य किंचित अहम विवक्षामि। वस्तुतः न केवलं केरल विश्वविद्यालयस्य अपितु केरल प्रान्तस्य महती पांडित्य परंपरा यथा सुंदरेश्वर महोदयाः माम् इदमिदानीमेव उक्तवन्तः। अहं तु एतत् स्वीकरोमि यत् अस्मिन् भारते वर्षे या काचित् वैदुष्य परंपरा अद्य विलसति तस्य मूलं केरल प्रदेश एव वर्तते। तत्कथं भगवता शंकराचार्येण ततः आरभ्य बदरीनाथ पर्यन्तं ज्ञानस्य या धारा प्रवाहिता सा एव ज्ञान गंगा अद्यत्वे त्रिवेणी रूपेण मंदाकिनी रूपेण समग्रे भारते समग्रे विश्वे समग्रे भूमंडले प्रवहति। कवित्वमपि तत्र बहुविधमासीत् केरलेषु अद्यापि वर्तते। तत्रत्यानां कवीनां विषये किं वक्तव्यं तत्र या काव्य परंपरा आसीत् तद्विषयेपि किं वक्तव्यम् अहं चिन्तयामि। आजीवनं यदि केरल प्रदेशे प्रणीतं साहित्यम् आश्रित्य यदि कोऽपि अध्ययनं करोति तर्हि कदाचित् नैकजन्मनां तत्र कालः अपेक्षितः भविष्यति। वस्तुतः ततः एव प्रसृता धारा अद्यापि अस्माकं समक्षे विद्यते। नैके कवयः अद्य संस्कृत क्षेत्रे लिखन्तः वर्तन्ते काव्यानां प्रणयनं कुर्वन्तश्च सन्ति। तेषु अभिराज राजेंद्र मिश्रः कश्चन महान् कविः वर्तते। भवन्तः जानन्ति यत् साम्प्रतिक संस्कृत साहित्यकारेषु अभिराज राजेंद्र मिश्रः मूर्धाभिषिक्तः वर्तते। सः साहित्यस्य सर्वासु विधासु स्वाभाविकतया कवयति। एवं नास्ति यत् परिश्रमपूर्वकं तस्य कवित्वं कुत्रचिदस्ति। सः वस्तुतः स्वाभाविक कविः वर्तते। तो सः स्वाभाविकतया कवयति। अयं कवीन्द्रः विलक्षणः अस्ति। अस्य शब्द वैभवमपि विलक्षणं वर्तते। अस्य वक्त्ररङ्गे भगवती भारती नृत्यतीव। तस्याः भगवत्याः सरस्वत्याः वीणाझङ्कृतिरवः कवेः राजेन्द्रस्य कंठस्वरेपि सर्वदा साक्षात्क्रियते सहृदयैः। विश्वस्मिन्नपि विश्वे सनातनीयं संस्कृत भाषा विविध विधा संबलितं प्राचीनतमं साहित्यं धारयति। अस्याः महति क्रोडे व्यास वाल्मीकि भास कालिदास मुख्याः महाकवयः चिक्रीडुः। रविरिव समग्रे भूमंडले प्रसारयन्ति ते कालिदासादयः महाकवयः भारतीयां साहित्य प्रणयन पद्धतिं। किंतु विचारे क्रियमाणे हस्तामलकवत् एतत् प्रतीयते यत् प्राचीनं संस्कृत साहित्यं भारतीयं गरिमाणं भारतीयं महिमानं भारतीयं परिवेशं चोपजीव्य प्रवर्तते। अद्य यथा समग्र भूमंडलेन विश्व संस्कृतिभिः वैश्वकेन साहित्येन च साकम् अस्माकं परिचयोऽस्ति न तथा प्राचीन काले आसीत्।
संप्रति समग्रमपि विश्वम एक निदायते अस्मद् भावबोधः समग्रम भूमंडलम अवगाहते। एतादृश परिस्थितौ प्राचीनायां संस्कृत भाषायां कवनं साधारणं नास्ति। वैश्विक भावबोधस्य अभिव्यक्तये अपेक्षते तादृशी भाषा यया समग्रोऽपि वैश्विको भावः अभिव्यक्तिं प्राप्नुयात्। विश्व साहित्येन सह संस्कृत साहित्यस्य प्रतिष्ठा तदैव भवितुमर्हति यदा संस्कृत कविः पौराणिकीं पद्धतिम् आश्रित्यापि सर्वथा अभिनव भावबोध संबलितं साहित्यं सृजेत्। केवलं महाकाव्य प्रणयनेन कथोपन्यासादि प्रणयनेन वा संस्कृतस्य प्रतिष्ठा सर्वथा न भवितुमर्हति। तत्कृते बहवीषु विधासु साहित्य सर्जनम् अपेक्षते। एतादृशेषु महाकविषु अभिराज राजेन्द्र मिश्रः नूनं विद्यते धुरिकीर्तनीयः। कवेरस्य सरस्वती समग्रं विश्वं विषयीकृत्य प्रवर्तते। अयं रचयति महाकाव्यं, विलिखति खंडकाव्यं, गायति गजल गीतिं, निबध्नाति भाषांतर छंदस्सु साहित्यं, कथयति कथाः, लघुकथाः, परिकथाः, कथानिकाश्च। अस्य एतस्य कवित्वं वस्तुतः सरस्वत्याः परिस्फुरणमेव। सः स्वयं कथयति, नाहं करोमि कवितामिह सारदैव, सात्मानमञ्चति यत् कमनच्छलेन, गंधं तनोति जलजं न निज प्रभावैः, विस्फूर्जितं सकलमेव तदर्क लक्ष्म्या। अर्थात अहम काव्यम न करोमि शारदैव वस्तुतः मत कवनच्छलेन आत्मानम अंजयति अर्थात व्यंजयति। सः दृष्टांत माध्यमेन एतत् प्रमाणीकरोति यत् जलजम अर्थात कमलम गंधम न तनोति, निज प्रभावैः गंधम न तनोति, तत्सर्वं वस्तुतः सूर्यस्य लक्ष्म्याः एव विस्फूर्जितं भवति। यथा कमलस्य विकासः सूर्यलक्ष्म्या भवति, तद्वत् मद्द्वारेण सा सरस्वती आत्मानं अंजति अर्थात आत्मानं व्यंजयति। एतादृशं तस्य स्वयमेव कथनं वर्तते। वस्तुतः आधुनिक संस्कृत साहित्ये नास्ति काचित् तादृशी साहित्य विधा यस्याम् अयं कविः निरर्गलं न कवयति। नास्ति तादृक् किमपि छन्दः यस्मिन् नास्य भारती भाति। महाकवेरस्य जन्म उत्तर प्रदेशस्य जौनपुर मंडलान्तः पातिनि द्रोणीपुराख्ये ग्रामे, वस्तुतः द्रोणीपुराख्यः द्रोणीपुरम् इति तस्य संस्कृतीकृतं नाम वर्तते। यतोहि तत्र भोजपुरी भाषायां तस्य दोनईपुर इति नाम वर्तते, तस्यैव संस्कृतीकरणं द्रोणीपुरम् इति वर्तते। तो तेषां जन्म द्रोणीपुराख्ये ग्रामे 24 ऊनविंश शतके दिसंबर मासस्य 26तमे दिनांके अर्थात 26 डिसेंबर 1942 इति दिनांके अभवत्। एतेषां मातुः नाम अभिराजी वर्तते। अतः अभिराजी नाम्ना एते स्वीयं नाम अथवा स्वीयम् उपाधिम् अभिराज इति कृतवन्तः सन्ति। एतेषां पितृचरणानां नाम दुर्गा प्रसाद मिश्रः इति आसीत्। एते अभिराज राजेन्द्र मिश्राः
अभिराजी दुर्गा प्रसाद मिश्रयोः द्वितीय पुत्रत्वेन जनिम लब्धवन्तः। एतेषाम् एकः ज्येष्ठः अग्रजः आसीत्, अपरस्य एकः अनुजः आसीत्। मध्यमः अयं पुत्रः, एकस्य नाम देवेन्द्रः, अपरस्य सुरेन्द्रः इति नाम। तो देवेन्द्रः, राजेन्द्रः, सुरेन्द्रः इति त्रयो भ्रातरः एते आसन्। जनिं लब्ध्वा वस्तुतः एतेषां गृहे पाण्डित्य परंपरा आसीत्। एतेषां पूर्वजाः संस्कृते अतीव दक्षाः आसन्। अतः जन्म अनन्तरम् एते ग्राम एव प्राथमिकीं शिक्षां लब्धवन्तः। तत्र प्राइमरी स्कूल यद् भवति, प्राथमिक पाठशाला या भवति, तत्रैव ग्रामे एव प्राथमिकीं शिक्षां लब्धवन्तः। अनन्तरम् एते उच्च शिक्षा लाभार्थं प्रयाग विश्वविद्यालयं प्रति गतवन्तः। इलाहाबाद यूनिवर्सिटी ऑफ इलाहाबाद प्रयाग विश्वविद्यालयः तदानीं स्ववैदुष्य वैदुष्यार्थं विश्वस्मिन्नपि विश्वे प्रसिद्धः आसीत्। एतेषां पितृव्यपादाः आद्याचरण मिश्र महोदयाः तत्र प्राध्यापकाः आसन्। इलाहाबाद विश्वविद्यालये अभिराज राजेंद्र मिश्राः तैः सह तत्र इलाहाबाद विश्वविद्यालयं गतवन्तः। तत्र ते अध्ययनं कवनं च आरब्धवन्तः। एते न केवलं संस्कृत भाषायां लिखन्ति स्म, अपितु यथा संस्कृत भाषायां लिखन्ति तथैव हिंदी भाषायां, तथैव भोजपुरी भाषायाम् अपि एतेषां कवित्वम् आसीत्, अस्ति च। यदा ते तत्र बीए प्रभृति कक्षासु पठन्तः आसन्, तदानीम् इलाहाबाद नगरे एव महाकविभिः सुमित्रानंदन पंत, सूर्यकांत त्रिपाठी निराला, महादेवी वर्मा एतादृशैः महाकविभिः एतेषां सम्पर्कः समभवत्। एतैः महाकविभिः अभिराज राजेंद्र मिश्रस्य तरुण कवेः, तदानीम् अयं तरुणः आसीत्, तो तरुण कवेः कवित्वं सादरम् अभ्यनन्दि। प्रयाग विश्वविद्यालये शिक्षां लब्ध्वा एते तत्रैव प्राध्यापकत्वं स्वीकृतवन्तः। एतेषां नियुक्तिः तस्मिन्नेव विश्वविद्यालये संस्कृत विभागे प्राध्यापक रूपेण संजाता। तत्र बहुवर्षाणि यावत् अध्यापनं कृत्वा एते हिमाचल प्रदेशस्थे शिमला विश्वविद्यालयं प्रति, हिमाचल विश्वविद्यालयं प्रति गतवन्तः। तत्रापि बहुकालं यावत् एते संस्कृत साहित्यस्य अध्यापनं कृतवन्तः। मध्ये इंडोनेशिया देशं प्रति अपि गतवन्तः। बहुषु देशेषु गत्वा ते स्वीयया प्रतिभया स्वीयेण वैदुष्येन च शिष्य मंडलीं समतोषयन्। एवं अयं न केवलं भारते वर्षे अपितु विश्वस्य नैकेषु देशेषु प्रसिद्धः वर्तते। अभिराज राजेन्द्रस्य कवित्वं यदा वयं पश्यामः तदा स्वयमेव सिद्धं भवति यत् अयं कविः स्ववयः प्रमाणादपि चतुर्गुणितानि महाकाव्यानि रचितवान् अस्ति। तत्र सन्ति खंडकाव्यानि, गीति संग्रहादीनि, कानिचित् नाटकानि, एकांकी रूपकाणि, एवं बहुविधा संबलितम् एतस्य कवित्वं वर्तते। अयं स्वकवित्व विषये स्वयं वदति यत् राजेन्द्र काव्यद्रुमस्य मूलं कालिदास कविता वर्तते।
तस्य काव्य द्रुमस्य तनुः अर्थात शरीरम श्रीहर्ष कविता अस्ति। तस्य पत्राणि जयदेव वचनम वर्तते। तस्य पुष्पम बिल्हड़ोक्ति वर्तते। पंडित राज काव्य गरिमा तस्य काव्य द्रुमस्य फलम वर्तते। एतादृशः निसर्गजः राजेंद्र काव्य द्रुमः विजयते। सः वदति जानकी जीवन महाकाव्यस्य प्रतिसर्गम अन्ते मूलम श्री कवि कालिदास कविता। मूलम श्री कवि कालिदास कविता श्रीहर्षवाणी तनुः। पत्रम श्री जयदेव देव वचनम श्रीविल्हड़ोक्तं सुमम्। श्रीमत् पंडित राज काव्य गरिमा यस्यैक पुष्पुण्यं फलम्। श्रीमत् पंडित राज काव्य गरिमा यस्यैक पुण्यं फलम्। जीव्याधंत निसर्गजोऽयमभिराट् राजेंद्र काव्यद्रुमः। राजेंद्र काव्यद्रुमः। एवं सह जानकी जीवनस्य महाकाव्यस्य प्रतिसर्गम अन्ते श्रूयम् एतत् कथनं प्रस्तौति। वस्तुतः अस्य प्रणीते द्वे महाकाव्ये वर्तेते जानकी जीवनं भावनावतरणं चेति। आर्यान्योक्ति शतकं प्रभृतीनि 20 प्रायाणि खंड काव्यानि सन्ति। वाग्वधूटी, मृद्विका, श्रुतिंभरे इत्यादीनि गीति संकलनानि, बहूनि नाटकानि, शतक काव्यानि, नाटिका, गद्य काव्यानि च एतस्य सर्वत्र विलसन्ति। अयं प्रत्यहं कवयति, नित्यं लिखति, प्रतिदिनं लिखति, प्रतिक्षणं काव्य सर्जने एव अयं व्यापृतः भवति। तो कवेः अभिराज राजेंद्र मिश्रस्य यद्यपि अतीव बृहत् कवित्वम् अस्ति, अस्य रचना संसारः अतीव विस्तृतः वर्तते। तथापि अत्र मम वस्तुतः कथानिका साहित्यम अथवा लघु कथा साहित्यम अथवा कथा साहित्यम आश्रित्यैव किंचित वक्तव्यम वर्तते। अस्य सप्त कथानिका संग्रहाः अथवा कथा संग्रहाः प्रकाशिताः सन्ति। प्रथमः कथा संग्रहः वर्तते इक्षुगंधा, द्वितीयः अस्ति रांगडा, तृतीया चित्रपर्णी, चतुर्थी पुनर्नवा, पंचमी कथा अस्ति अभिनव पंचतंत्रम, षष्ठी कथा छिन्नमस्ता। एते सर्वेपि कथा संग्रह रूपेण सन्ति। कांतार कथा इति सप्तमः कथा संग्रह अथवा सप्तमी कथा वर्तते कांतार कथा। एवं सप्त कथा संग्रहाः अस्य प्रकाशिताः सन्ति। नैके प्रकाशनाधीनाः अपि सन्ति। यदा वयं पश्यामः संस्कृत प्रतिभा प्रभृति पत्रिकासु एतस्य नैकाः कथाः प्रकाशिताः सन्ति, यासां प्रकाशनं संग्रह रूपेण अद्यापि न जातमस्ति। अस्य या प्रथमा कथा कृतिः वर्तते, प्रथमः कथा संग्रहः वर्तते, तस्य प्रकाशनानन्तरम् एतेन तस्यामेव कथा तस्मिन्नेव कथा संग्रहे अनेन साहित्य अकादमी इति काव्य जगतः सर्वोत्तमः पुरस्कारः लब्धः। वस्तुतः गद्य कृतिम् आश्रित्य साहित्य अकादमी पुरस्कारेण ये केचनपि सभाजिताः आसन्, तेषु तदानीम् अभिराज राजेंद्र मिश्रः
सर्वतो न्यूनवयस्कः आसीत्। वस्तुतः अस्य प्रति काव्यं किंचित नूतनमेव भवति, किंतु अत्र इक्षुगंधा कथायाम् एतेन ग्राम जीवनस्य, वस्तुतः अभिराज राजेंद्र मिश्रः विदेशेषु अपि उषितवान्, नगरे उषितवान्, किंतु अस्य ग्राम प्रीतिः यादृशी वर्तते। ग्राम जीवने यथा अस्य मनोरमते न तथा नगर जीवने अस्य मनः रमते। अत्र कथाः सन्ति, नैकाः कथाः सन्ति निबद्धाः। तत्र सुखसहित प्रक्षिका इति एका कथा अस्ति, अपरा अस्ति शतपर्विका, ततः अन्या वर्तते अनामिका, तदनन्तरं भग्नपञ्जरः, अनन्तरम् एकहायनी, तदनन्तरं ताम्बूलकरङ्कवाहिनी इत्येवं कथाः अत्र संगृहीताः सन्ति। एताः सर्वाः अपि कथाः प्रायशः दूर्वा प्रभृति पत्रिकासु अपि पूर्वं प्रकाशिताः आसन्। तदनन्तरं कथा संग्रह रूपेण इक्षुगंधा शीर्षकेण, इक्षुगंधा इति शीर्षकं यत् कथा संग्रहस्य वर्तते तदपि एकां कथाम् आश्रित्यैव वर्तते। इयं सुखसहित प्रक्षिका एकस्य कस्यचित् अतीव निस्सहायस्य विद्यार्थिनः जीवनस्य वर्णनं वर्तते। तथैव शतपर्विकाया कथा वर्तते। शतपर्विकायां कथायाम् अस्माकं समाजे प्रचलितायाः पुत्र मोह परंपरायाः कश्चित् किंचित पल्लवनं वर्तते। अद्य कन्यकानां तथा महत्वम् अद्य तु अस्ति, किंतु तथापि समाजे यदि कस्यचित् केवलं पुत्री भवति, पुत्राः न भवन्ति, तदा सः अतीव दुःखितः भवति। अभिराज राजेंद्र मिश्राः शतपर्विकायां कथायाम् एतस्य अतीव विरोधं कृतवन्तः। सप्तकन्यकानां यः पिता वर्तते, पुनः पुनः तस्य पुत्रमोहः जागर्ति, सः वस्तुतः कन्यकाभिः एव अन्ते पाल्यते। वार्धक्ये तस्य पुत्राः किमपि कार्यं न कुर्वन्ति, साहाय्यं न कुर्वन्ति। सः अतीव कष्टम् अनुभवन् भवति। तदानीं तस्य पुत्रः एव तस्य साहाय्यं कुर्वन्ति। एतत् सर्वं वृत्तान्तं शतपर्विका इति कथायां अभिराज राजेंद्र मिश्रेण अतीव मनोहारितया वर्णितं वर्तते। अनामिका कथायां कयाचित् मात्रा या माता अस्ति, तया मात्रा नवजात कन्यायाः कस्याचित् परित्यागः वर्णितः वर्तते। तदनन्तरं भग्नपञ्जरः या कथा अस्ति, तत्र विधवा वैधव्य दोष दूषितस्य जीवनस्य वर्णनम् अस्ति। एवमेव एका हायनी इति कथा या अस्ति, तत्रापि कस्याचित् कन्यकायाः एव वर्णनम् अस्ति। ताम्बूलकरङ्कवाहिनी इति बाणभट्टस्य कादम्बर्याम् अयं शब्दः अस्माभिः श्रुतः वर्तते। तो ताम्बूलकरङ्कवाहिनी या कथा अस्ति, सा ऐतिहासिक परिवेशम् आश्रित्य प्रणीता वर्तते, यत्र गर्भपातादयः ये अस्माकं दोषाः सन्ति समाजस्य, ते दोषाः वस्तुतः वर्णिताः वर्तन्ते। एवं रांगडा या कथा अस्ति, तो रांगडा इति शीर्षकं वर्तते। इंडोनेशिया देशे काचित्
यथा अस्माकं देशे दुर्गा अस्ति, महाकाली वर्तते, महालक्ष्मी वर्तते, तद्वत् काचित् देवी तत्र अस्ति, या रांगडा देवी वर्तते। सा तत्रत्या महाराज्ञी आसीत्, महाराजस्य पत्नी आसीत्। तो वस्तुतः इयम् अतीव विस्तृता कथा वर्तते, किन्तु अस्याः कथायाः अतीव महत्त्वं वर्तते ऐतिहासिक दृष्ट्या। एते रांगडा कथायाम् एका कथा अस्ति कुलदीपकः, अपरा कथा वर्तते अधमर्णः, पुनः कुक्की, चंचा, महानगरी, एकचक्रः, पोतविहगौ, सिंहसारिः, अंतिमा कथा च अस्ति रांगडा। यां कथाम् आश्रित्य अस्य संग्रहस्य शीर्षकं दत्तं वर्तते। तो एवं रांगडा कथायाम् एताः कथाः विलसन्ति। चित्रपर्णी यः कथा संग्रहः अस्ति, तस्मिन् कथा संग्रहे 62 लघु कथाः संकलिताः वर्तन्ते। एतासां कथानां कलेवरं पृष्ठात्मकं द्विपृष्ठात्मकं वा वर्तते। अतः अद्यत्वे या काचित् अभिनवा विधा लघु कथानां वर्तते, तां विधाम् आश्रित्य अत्र संकलिताः कथाः प्रणीताः सन्ति। अत्रापि अभिराज राजेन्द्र मिश्रेण समाजस्य आधुनिक्याः समस्याः एव चित्रिताः वर्तन्ते। यथा जामाता इति एका कथा अस्ति। प्रतिशोधः, निर्णयः, आद्यन्तं, दायित्वबोधः, द्विसन्धानं, वरान्वेषणे अद्यत्वे कियत् कष्टं भवति इति अत्र चित्रितम् अस्ति। साक्ष्यं, युद्धविरामः, नयनयोर्भाषा, दृष्टिलाभः, वेतनं, छागबलिः, वाहन सार्थक्यम, वृद्धा महिषी, लयेरिका, नियुक्ति, मद्य निषेधा, गुरुदक्षिणा, कोनुकर्णीयः, कल्पवृक्षा, देवकृपानुभवः, परिवर्तनम, न्यायाधीशः, साध्वसं, वैराग्यम, यशोलिप्सा, कृतज्ञः, इदं प्रथमतया, ऊर्ध्वरेताः, आत्मविश्लेषणम, अभिरुचिः, पितुर्हृदयं, मूल्यांकनम, राष्ट्रपति पुरस्कारः, दुर्गम पथा तत्कवयो वदन्ति, प्रेरणा, प्रीतियोगः, अवमानना, 50 वर्ष परवर्ती पत्रम, अभितप्तमयः, रक्षा कवचम, दुस्सहम, पितृभक्ति, ज्योतिष महात्म्यम, पिशाचः, गौर्याः वरः, कंटकम, एतादृश्यः लघु कथाः अत्र 62 कथाः संकलिताः सन्ति। अत्र पदे पदे युगबोधः वर्तते। कवेः अनुभूतिः कीदृशी वर्तते समाजम् आश्रित्य, तत्सर्वम् अयम् अत्र प्रतिपादयति। ये केचन वदन्ति यत् संस्कृतं केवलं क्लासिकल लैंग्वेज वर्तते अथवा शास्त्रीय भाषा वर्तते, तैः एषा कथा अवश्यं पठनीया। आधुनिक संस्कृत साहित्ये अस्माकं कविभिः या शब्द निर्माणस्य काचित् परंपरा उद्भाविता वर्तते, ते वस्तुतः आधुनिक भावबोधार्थम अपेक्षितानां शब्दानां सपद्येव रचनां कुर्वन्ति। यतो हि संस्कृत भाषा शब्द दरिद्रा नास्ति, केवलम् अस्माकं निर्माणस्य भवति आवश्यकता। अस्माकं धातवः सन्ति, प्रत्ययाः सन्ति, तादृश शब्दानां निर्माणार्थं व्याकरण शास्त्रमपि वर्तते। अतः एते किं कुर्वन्ति, एते अपेक्षितानां पदानां झटिति निर्माणं कृत्वा प्रयोगं कुर्वन्ति। तो एतादृश नूतन शब्दानां प्रयोगः वस्तुतः अत्र बहुत्र कृतः वर्तते। पुनः ये अस्माकं लोक भाषा प्रचलिताः भावाः सन्ति, तेषामपि सन्निवेशः अत्र कृतः। अन्ते हम केषाञ्चित् तादृश शब्दानाम् अथ च केषाञ्चित् तादृश पदानाम् उदाहरणं दास्यामि। अस्माकं या अभिराज राजेन्द्र मिश्रस्य अपरः एकः कथा संग्रहः वर्तते, पुनर्नवा। अत्र पुनर्नवा इति कथा संग्रहे
एकादश कथाः संकलिताः सन्ति। तत्र प्रथमा कथा वर्तते संकल्पः, द्वितीया अस्ति सपत्नी, तृतीया अस्ति वाग्दत्ता, चतुर्थी अस्ति नर्तकी, पंचमी अस्ति न्यायम अहम करिष्ये, षष्ठी कथा ध्रुव स्वामिनी, सप्तमी वंध्या, अष्टमी न्यासरक्षा, नवमी मरुण्यग्रोधः, दशमी पुनर्नवा, अथ च एकादशी या कथा वर्तते एकादश क्रमे। सा कथा अतीव महत्वपूर्णा कथा अस्ति। अनाख्याता बाणभट्टात्म कथा। बाणभट्टस्य या आत्मकथा अनाख्याता अस्ति तद विषये कविना बहु सम्यक्तया किमपि लिखितं वर्तते। वस्तुतः अहम एक पूर्वम् उक्तवान् यत् अयं यः लघुकथा शब्दः वर्तते स लघुकथा शब्दः लघुकथानां कृते अद्यत्वे कथानिकेति शब्दः प्रयुज्यते सर्वत्र। अस्माभिः शीर्षके यद्यपि कथा इति शब्दः दत्तः वर्तते, किन्तु एते कथानिकेति शब्दं प्रयुञ्जन्ति। तत्र अग्निपुराणे गद्यकाव्यस्य पंचभेदाः वर्णिताः सन्ति। आख्यायिका, कथा, खंडकथा, परिकथा, कथानिका इति। आख्यायिका, कथा, खंडकथा, परिकथा तथा कथानिकेति मन्यन्ते गद्यकाव्यं च पंचधा। हेमचंद्रस्य काव्यानुशासनेपि गद्यकाव्यस्य 12 भेदाः लभ्यन्ते। तत्सर्वम् आश्रित्य एतैः आधुनिक कविभिः लघुकथानां कृते हिंदी प्रभृति भाषासु यत् कहानी इति शब्देन प्रसिद्धं वर्तते तादृश कथानां कृते कथानिका इति शब्दस्य प्रयोगः क्रियते। अहम् उक्तवान् यत् राजेंद्र मिश्र महोदयानां यत् कवित्वं वर्तते, कथाकर्तृत्वम् अस्ति, तत्र बहु किमपि वैलक्षण्यं राजते। एतैः वस्तुतः अस्माकं देशे याः समस्याः सन्ति तासां निरूपणे अतीव दक्षाः सन्ति। सर्वथा तादृश समस्यानां समाधानं कथं भवेत्, कथं च अस्माकं या पारंपरिकी मर्यादा वर्तते तस्याः संरक्षणं भवेत्, अस्माकं या पारंपरिकी विद्या वर्तते तस्याः कथं संरक्षणं भवेत् इति एतत् सर्वं चिन्तयन्नेव भवति अयं कविः। अयं वस्तुतः परंपरायाः पक्षपाती वर्तते, किंतु सर्वथा परंपराम् आश्रित्यैव सर्वं करणीयम् इति सर्वदा सः न वदति। यत्र कुत्रापि आवश्यकता अस्ति तत्र परंपरायाः संशोधनम् अपि कर्तुं शक्यते। तत्र भग्नपञ्जरः या कथा वर्तते तत्र सः समाजस्य कृते अतीव क्रोधं प्रदर्शयति। वस्तुतः यस्य देशस्य नारी वर्तते तस्याः नार्याः कृते ये केचन कलुषहृदयाः जनाः सन्ति तेषां कीदृशी दृष्टिः भवति तत्सर्वम् अत्र भग्नपञ्जर कथानके सः अतीव नैपुण्येन वर्णयति। सः वदति वस्तुतः एतत् अयं यः समाजः वर्तते सः अतीव केषुचित् विषयेषु अतीव दुर्बलः वर्तते। सः वदति का कथा ज्ञानमौढ्य जडताग्रस्तस्य समाजस्य विमुक्तनासा रज्जुरिव क्रमेलकः। अयं शब्दः वस्तुतः अभिराज राजेंद्र मिश्रेण प्रणीतः वर्तते। अस्य प्रयोगः पूर्वं कुत्रचित् अस्ति वा न वा इति विचारणीयः पक्षः।
सा वदति विमुक्त नासा रज्जुरिव क्रमेलकः यथा उष्ट्रः विमुक्त नासा रज्जुः भवति तदा सः पंथानं न समीक्षते तदवत् विमुक्त नासा रज्जुरिव क्रमेलकः नायं पंथानं समीक्षते अयं समाजः न तस्य कापि निश्चिता विचारसरणिः न वा स्थिरो निर्णयाधारः समाजस्तु स्वार्थान्धः क्वचित् अमृतमपि विषं घुष्यति क्वचित् पुनर्विषमपि अमृतम् किं वेश्यागामिनो मंदिर प्रवेशान् निवार्यन्ते अयं वदति किं वेश्यागामिनो मंदिर प्रवेशात् निवार्यन्ते किं वा पत्नीभिः शरीर भोगान् निषिध्यन्ते समाजोऽयं केवलम् असहायानां दोषान् पश्यति अयन्तु शातयति केवलम् आर्जवोपेतान् न तावत् रावण जरासन्ध कंस प्रभृतीन् एतादृशम् एतद् यद् वाक्यं वर्तते तद् वाक्यम् अस्ति पुनर्नवा इति कथायाम् एवं भग्नपञ्जरे समाजमाश्रित्य पुनः अयं वदति समाजोऽयं न शीलमपेक्षते न सौन्दर्यमाद्रियते न वैदुषीं प्रशंसति न धनवैभवं गणयति न चरित्रे स्निह्यति न दुराचरणाय कुप्यति विचित्रा खलु अस्य मूल्यांकन पद्धतिः स्वार्थानुकूलम् अवसर मात्रं निभालयति अयं समाजः एवं भग्न पंजरे अयं समाजं प्रति स्वीयं भावं प्रकटयति अस्य महाकवेः महती सूक्ष्मेक्षिका वर्तते अयं बाह्यावरणं विभिद्य वस्तुतः अंतस्थले स्थितं यत् सत्यं वर्तते तस्य साक्षात्कारं करोति गृहे भवतु वने वा कार्यालये भवतु यात्रायां वा नदी तटे भवतु मार्गे वा अट्टालिकायां भवतु कुट्यां वा भारत देशे भवतु अथवा विदेशे एतेषु सर्वेषु अयं समग्रं दृश्यजातं कविः पश्यन् भवति मसृणं तस्य हृदयं सर्वं समाजे दुर्विलसितं दृष्ट्वा अयम् अतीव पीडाम् अनुभवति कविः अभिराज राजेंद्र मिश्रः सर्वाः घटनाः आत्मसात् करोति तदनन्तरं सः लिखति सः पश्यति यद् अद्य मनुष्यः अयथार्थ क्रियारंभी जातः वर्तते अतीव तुच्छ कर्मसु सः व्यापृतः वर्तते तस्य आयुः निरन्तरं क्षीणं भवति कदाशायां प्रत्येकं मनुष्यः बद्धो वर्तते दुःखदावाग्नौ सर्वोपि मानव समाजः ज्वलति कामनानां सागरे अयं मज्जितोऽस्ति सर्वत्र चीत्कारं करोति एतत् सर्वं दृष्ट्वा वस्तुतः अभिराज राजेंद्र मिश्रस्य हृदयं द्विधा विभक्तं भवति एतत् सर्वं अयं कविः स्वीयासु कथासु वर्णयति अयं नारी हृदयस्य रहस्योद्घाटने अतीव दक्षः वर्तते एतस्य कथासु नारी हृदयस्य नाना भावाः प्रकटिताः भवन्ति नारी कुत्रापि शान्तिम् अनुभवति शान्तिम् अनुभवति क्वचित् सा क्रूरा अपि भवति क्वचित् सरसा भवति क्वचित् रौद्रा भवति क्वचित् स्वातन्त्र्यम् अनुभवति क्वचित् विवशा भवति क्वचित् कुसुम कोमला भवति क्वचित् च अतीव कठोर रूपिणी अपि भवति एतत् सर्वं अभिराज राजेंद्र मिश्रः वर्णयति यदा तपति इति नाम्नी काचित् बालिका अस्ति सा बालिका स्वपितुः गृहे क्रीडन्ती भवति पितुः प्रांगणे गृहांगणे क्रीडति पिता तया सह अतीव प्रसन्नः अस्ति तस्याः क्रीडनेन सः प्रतिदिनम् अतीव सुखम्
अनुभवति, किंतु कालांतरे किं भवति, तस्याः तपत्याः पिता दिवंगतः जायते, सा अतीव लघ्वी बालिका अस्ति, किंतु तस्याः दौर्भाग्यात् तस्याः पिता यदा दिवंगतः भवति, सा च यौवनावस्थां प्राप्नोति, तदानीं समाजे तस्याः कीदृशी अवस्था भवति इति राजेंद्र मिश्रः बहु सम्यक्तया वर्णयति। सा भवति वदति यत् तपती नाम्न्याः तस्याः कन्यायाः कांचन तप्त कांचन देह दृष्टिं दृष्ट्वा अस्माकं ये समाजस्य कंटकाः सन्ति ते तया सह बहु दुराचरणं कुर्वन्ति। सा आजीविका निमित्तं यत्र कुत्रापि गच्छति तस्याः वस्तुतः कीदृशम् अपमाननं भवति इति अतीव नैपुण्येन समाजस्य इमां समस्यां दुर्दशां च अभिराज राजेन्द्रः वर्णयति। एवमेव अभिराज राजेन्द्र मिश्रः बहुत्र परंपराणां भञ्जनमपि करोति इति प्रतीयते। वस्तुतः तत्र समाजस्य कृते यत् अपेक्षितम् अस्ति तदेव सः वर्णयति, किन्तु अस्माकं एवं प्रतीयते यत् अत्र अयं परंपरायाः विरोधं कुर्वन् अस्ति। राष्ट्रस्य आत्मभूत तत्त्वं यत् वर्तते सतीत्वं, तस्य सतीत्वस्य सर्वात्मना रक्षणे अभिराज राजेन्द्रस्य महती प्रीतिः वर्तते। पतिः कीदृशः अस्ति इति अस्माकं भारतीया ललना, अस्माकं भारतीया या स्त्री वर्तते सा कदापि न गणयति। सः दरिद्रः अस्ति अथवा अतीव धनवान् अस्ति, सः सुंदरः अस्ति अथवा कुरूपः अस्ति, सः पंगुः अस्ति अथवा सर्वांग संपन्नः अस्ति, एतत् सर्वम् अस्माकं भारतीया नारी न परिगणयति। अभिराज राजेन्द्र मिश्रस्य कथायाः चंचा इति या कथा वर्तते, तस्याः कथायाः नायिका या अस्ति मुन्नीबाई। सा मुन्नीबाई वदति स्वीयं पतिम् आश्रित्य, मौराजिको वा स्यात् मार्दंगिको वा। मौराजिका अर्थात मूरजवादकः, मार्दंगिका अर्थात मृदंगवादकः। मौराजिको वा स्यात् मार्दंगिको वा, ब्राह्मणो वा स्यात् चांडालो वा, परंतु ममायं स्वामी, ममायं प्रीततमः, मम पूज्यतमः देवाधिदेवः, अनेनैव संततिमती सौभाग्यवती चास्मि, अतः अहम न अस्य परित्यागं करिष्यामि इति चंचा कथायां मुन्नीबाई यदा जनाः वदन्ति यत् भवती परम सुंदरी अस्ति, एतत् अयं भवत्याः पतिः मौराजिकः वर्तते, अनेन सह किमर्थं भवती दरिद्रेण सह निवसति, एतत् सर्वं यदा पक्षः आयाति चंचा कथायां, तदा अभिराज राजेन्द्र मिश्रः एतत् पक्षम् उपस्थापयति। भारतीयायाः नार्याः हार्दिकं भावम् अत्र प्रस्तौति। एवमेव अग्रे सा मुन्नीबाई स्वकन्यकानां कृते उपदेशं ददाति। तस्याः या कन्या अस्ति सोमा, सा सोमा केनचित् धनाढ्य प्राध्यापकेन सह प्रणयपाश बद्धा भवति। तदानीं सा यत् वदति तत् वस्तुतः अस्माकं समाजस्य कन्यकानां कृते अद्यापि उपनिषद् वाक्यं वर्तते। सा वदति, वत्से प्रणय सूत्रे विच्छिन्ने सति नार्येव पराजयं पश्यति न पुरुषः। प्रकृत्या शरीरेण समाज दृष्ट्या वा नारी परम दुर्बला वत्से, यतो हि उभय साधारणेपि संभोग सुखे गर्भं तु नार्येव धारयति न पुरुषः। कुलटा व्यभिचारिणी
वा सैव ख्याप्यते न पुरुषः कलंकिते जीवने जीवनम सैव दुर्वहति न कलंकितम जीवनम सैव दुर्वहति न खलु पुरुषः। अतः यः प्रेम संबंधः अस्ति स प्रेम संबंधः वस्तुतः धनम दृष्ट्वा रूपम दृष्ट्वा इत्यादि दृष्ट्वा न करणीयः। वस्तुतः तस्य पुरुषस्य योग्यतां दृष्ट्वा एव एतादृशः प्रणय संबंधः करणीयः। तो अविराज राजेंद्र मिश्रः पुराणमित्येव न साधु सर्वम् इति धिया सर्वं स्वमन्तव्यं यदस्ति तत् स्वीयासु कथासु निरूपयन् भवति। वस्तुतः कथासु षट् तत्वानि अनिवार्याणि भवन्ति। एकं भवति वस्तु, पात्रं, संवादः, परिवेशः, शैली, उद्देश्यं च। वस्तु, पात्रं, परिवेशः, शैली, उद्देश्यं च इत्यादीनि यानि कथायाः अनिवार्य तत्वानि सन्ति तानि सर्वाण्यपि कथायाः अनिवार्य तत्वानि अभिराज राजेंद्र मिश्रस्य कथासु विलसन्ति। अभिराजीय कथानां वस्तु तत्वं यद् भवति तत् सर्वथा अद्यतनं भवति। अद्यतनं भवति इति कृत्वा तत्र नावीन्यमपि आयाति। तस्य पात्राणि वस्तुतः न पुराण प्रसिद्धानि भवन्ति अपितु आद्यतन समाजस्यैव पात्राणि तत्र गुम्फितानि सन्ति। अतः पात्रेषु आधुनिकता अथवा समकालिकता दृश्यते। संवादेषु अपि नवीनता तत्र भवति। अयम् एते संवादाः पौराणिकीं कथां न अवगाहन्ते अपितु एतादृश अस्माकं काले यत् किमपि भवति तदेव आश्रित्य ते प्रवर्तन्ते। अनन्तरं यः परिवेशः अभिराज राजेंद्र मिश्रस्य कथानां भवति सः अस्माकं पार्श्वे अस्माकं समाजे यत् किमपि अस्ति तदेव भवति। अतः तत्रापि नावीन्यम् अस्माभिः तेषाम् अवलोक्यते। किन्तु अस्माकं यः अयं कविः वर्तते अभिराज राजेंद्र मिश्रः सः तस्य कथासु वस्तुतः कथानां यद् उद्देश्यं वर्तते अतीव महत्वपूर्णं यः पक्षः अस्ति कथानां तद् भवति उद्देश्यं। तत् उद्देश्यं भवतु आधुनिक समस्यानां समाधानम्। किन्तु अयं तत् समाधानं परंपरायामेव अन्विष्य ददाति। सर्वथा नवीनं समाधानं यदि कश्चन ददाति तर्हि कदाचित् अस्माकं भारतीय समाजः स्वीकरिष्यति वा न वा। किन्तु अयम् अस्माकं परंपरायां प्राप्तं यत् समाधानम् अस्ति तत्रैव किञ्चित् संशोधनं विधाय एतत् करोति। भगवान् मर्यादा पुरुषोत्तमः भगवान् रामः यथा कदापि मर्यादायाः अतिक्रमणं न करोति तद्वत् अयमपि मर्यादायाः अतिक्रमणं न करोति। वस्तुतः अयं तादृशं समाधानं प्रस्तौति यत् भारतीयतायाः प्रतिकूलं न भवति। एतत् सर्वम् अयं कविः अतीव नैपुण्येन अतीव चातुर्येण अतीव सरलया गिरा अतीव सौहृदतया करोति। अतः वस्तुतः वयं यदा पश्यामः यत् हिंदी प्रभृति भाषासु यत् साहित्यं रचितं वर्तते तत्र प्रगतिशीलतायाः प्रदर्शनाय अस्माकं ये परंपरायां प्रसिद्धाः विषयाः सन्ति तासां सर्वथा भञ्जनं ते कुर्वन्ति
तसां तादृश पारंपरिक विषयाणां कृते तेषु हिंदी प्रवृत्ति भाषा कविषु तावान् आदरः न भवति, किंतु अयं यः अभिराज राजेंद्र मिश्रः वर्तते सः प्रगतिशीलत्वम् आचरन्नपि परंपरायाः अपमाननं न कुत्रापि करोति, परंपरायाः भंजनं न कुत्रापि करोति। अयं भारतीय गार्हस्थ धर्मस्य उन्मूलनम् अथवा दुश्चरित्रतायाः प्रशस्तिं न कुत्रापि करोति। सहृदय मनांसि आवर्जयितुम् अयं पारंपरिकं तथ्यं सर्वत्र स्थापयति। अतएव एतस्य काव्येषु यथा वयं पश्यामः तदा एवं आयाति यत् अयं व्यवहारे अतीव निपुणः वर्तते। धर्मशास्त्रेपि अस्य वैचक्षण्यम् अतीव अस्ति। शास्त्रमर्यादायाः रक्षणे अयं दत्तावधानः वर्तते, काव्यमर्यादायाः अपि रक्षणे अयं दत्तावधानः वर्तते, सामाजिकमर्यादायाः रक्षणेपि अयं दत्तावधानः वर्तते। अयम् असहाय स्त्रीणां, वैधव्य दोष दूषितानां स्त्रीणां, परित्यक्तानां, सौभाग्यमण्डितानां सर्वासां स्त्रीणां कृते अतीव पूज्य पदं प्रयुनक्ति। एताः सर्वाः अस्माभिः पूजनीयाः। यदा वयं स्त्रीणां सम्माननं करिष्यामः तदैव अस्माकं समाजः वस्तुतः वन्दनीयः भविष्यति इति सर्वम् अभिराज राजेंद्र मिश्रः स्थापयति। एतस्य शैली वस्तुतः अतीव सरला वर्तते। कथानां या शैली अस्ति तत्र सरला अस्ति। वस्तुतः अयं तादृशम् उपमानम् अन्विषति यत् तस्य कथ्यं सर्वथा अभिव्यञ्जति व्यञ्जयति। वयं पश्यामः यत् अयं क्वचित् समास बहुलां शैलीं समाश्रयति, क्वचित् वर्ण विषयानुसारेण अल्प समासां शैलीं स्थापयति, क्वचित् असमासा शैली भवति, क्वचित् इयं सालंकारा भवति, क्वचित् अनलंकारा भवति, क्वचित् व्यंग्य प्रधाना भवति। एतादृशं सर्वं अयं स्वीकृत्य प्रवर्तते। नवीनतायाः रक्षणाय अयं केवलं परंपरायाः भञ्जनं न करोति, अयं प्रतिवातं नीयमानस्य चीनांशुकैव पश्चादेव धावति। एवं परंपरातः किंचित विषयम् आकृष्य अयं किं करोति, आधुनिकतायाः संदर्भे तस्य प्रयोगं करोति। अयं अस्य या शैली वर्तते तत्र वस्तुतः वयं पश्यामः यत् अतीव सारल्यम् उत्पाद्य सः कठिनात् कठिनतरं विषयं सः उपस्थापयति। अयम् अस्माकं अहं पुनः पुनः तद् वदामि यत् नारीणां स्थिति विषये, नारीणां रक्षण विषये अयम् अतीव चिंता युक्तो वर्तते। अतः कस्याश्चित् दरिद्र कन्यायाः अथवा यस्याः कस्याश्चिदपि कन्यायाः विवाहार्थम् अथवा तस्याः संरक्षणार्थम् अयं बहु किमपि वदति। सः वदति, एकत्र विधवा विवाह प्रसंगम् आश्रित्य सः वदति, सर्वाः अपि स्मृतयः सर्वेपि महर्षयः, अत्र एतस्य पदप्रयोगः द्रष्टव्यः, अनेनैव शैली अपि अस्य प्रमाणिता भवति। सर्वाः अपि स्मृतयः
सर्वेपि महर्षयः विधवा विवाहं समर्थयन्ते। यथा वर्षाजाल परिवाहेन अपे सलिलापि वापि परमार्थतः शुध्यति तथैव नारी अपि सर्वथा शुद्धताम् अर्हति इति स्मृतयः समुपदिशन्ति। स्वयं ब्राह्मर्षि वसिष्ठ एव कथयति तस्मान् निष्कलुषाः स्त्रियः न स्त्री दुष्यति स्त्रियो मेध्यास्तु सर्वतः इति पुनश्चासौ ब्रवीति। स्वयं विप्रतिपन्ना वा यदि वा विप्रवासिता बलात्कारोपभुक्ता वा चोर हस्तगतापि वा न त्याज्या दूषिता नारी नास्यास्त्यागो विधीयते पुष्पमासम उपासित ऋतुकालेन शुध्यति। एवं धर्म लक्षण कारणां मतानि आश्रित्य सः स्वयमेव प्रमाणम् उपन्यस्यति। ब्राह्मर्षि वसिष्ठस्तु प्रसंगांतरे भूयोपि भणति यत् बलादपहृता मंत्रविधि पूर्वकम् अपरिणीता कन्यैव भवति अपहरण मात्रेण नासौ दूषिता भवति। एतस्याः विवाहः सर्वतः शास्त्र सम्मतः वर्तते। एवं बहूनि अस्माकं बह्व्यः याः समस्याः अस्माकं समाजे वर्तन्ते ताः आश्रित्य अभिराज राजेन्द्र मिश्रः स्वीयं निर्णयं ददाति। वाग्दत्ता एका अस्य कथा वर्तते। वाग्दत्ता कथायां धर्मदर्शनस्य प्राध्यापकः आचार्यः उमाचरण शुक्लः वर्तते। तस्य उमाचरण शुक्लस्य अत्यन्तः सदाचारी यः पितृभक्ता पुत्रः वर्तते गोविंद नाम। स गोविंदः अमेरिका देशे निवसन् भारतीय धर्मदर्शनं या न जानाति तया जेनी नाम्न्या कयाचित् कन्यया विवाहं करोति। सः किं करोति तां जेनी नाम्नीं कन्यां तत्र भारतं प्रेषयति। अथ च भारतं संप्रेष्य सः स्वपितुः आनुकूल्यम् अथवा अथ च तस्य स्वपितुः स्वीकृतिं प्राप्यैव तया सह विवाहं करोति। अथ च भारतीयतायाः संरक्षणं करोति। अभिराज राजेन्द्र मिश्रा एवं पक्षं स्थापयति यत् यत्र कुत्र यत्रत्यापि भवतु कन्या यस्मिन् कस्मिन्नपि धर्मे तस्याः जन्म जातं स्यात् किन्तु भवद्भिः एतत् सर्वं तस्याः अंगीकारः तदैव करणीयः यदा भवतां पित्रोः अनुमतिः अस्ति। तो सा यः गोविन्दः वर्तते सा जेनी नाम्न्या कन्यया विवाहं करोति अमेरिका देशे किन्तु तस्याः अनुमतिः पितुः सकाशात् तस्य विवाहस्य स्वीकृतिं पितुः सकाशात् स्वीकरोति। एवं तत्र अभिराज राजेन्द्र मिश्रस्य एतत् अस्ति। पुनः समाजे अस्माकं महानगरी तस्य कथा वर्तते। तस्य महानगरी कथायां यात्रा काले यदा वयं लौहपथगन्त्रे अथवा ट्रेन द्वारा यात्रां कुर्मः तदा कीदृशी समस्या आयाति इति सर्वं अभिराज राजेन्द्र मिश्रः वर्णयति। तत्र वस्तुतः केचन भवन्ति यत् समस्याः अनादृत्य बलिवर्धवत् खादन्तः भवन्ति तत्सर्वं वर्णयित्वा अयं बहु सम्यक्तया हासमपि उत्पादयति। अभिराज राजेन्द्र मिश्रस्य कथासु एकं एतदपि वैशिष्ट्यमस्ति यत् सः अत्यंत संश्लिष्टां अलंकारयुक्तां शोभाढ्यां च भाषां प्रयुनक्ति। तस्य स्वभावोक्ति प्रयोगः अतीव हृदयावर्जकः भवति। सहृदयानां हृदयं च तत् अतीव आनन्दयति। एकम् उदाहरणम् अहम् अत्र ददामि। तिवारी शिवमूर्ति अस्माकम् उत्तर भारते वस्तुतः तिवारी शुक्लः पाण्डेयः इत्येतादृशाः ब्राह्मणानाम् इयं संज्ञा भवति। यावत् तिवारी शब्दस्य प्रयोगः नास्ति पाण्डेय शब्दस्य प्रयोगः नास्ति तदा तावत् तस्य प्रतिष्ठा न भवति इति जनानां हृदये अस्ति।
भवतां तत्र दक्षिणदेशे केरलादिप्रदेशेषु तथा नास्ति। तो अस्माकं तिवारी शिवमूर्तिः, पश्यन्तु ग्रामे यः पुरुषः अस्ति स कथं किं करोति। तिवारी शिवमूर्तिः दन्तच्छिद्रेषु संसक्तान् अन्नकणान् भोजनानन्तरं यदा भोजनं करोति कश्चन वृद्धः, तदा तस्य दन्तच्छिद्रेषु अन्नकणाः संसक्ताः भवन्ति। तदा किञ्चित् सः एकं तृणादिकं किञ्चित् गृहीत्वा तस्य मार्जनं करोति, अनन्तरं ताम्बूलं खादयति। एतत् कथं स्वाभाविकतया वर्णयति अभिराज राजेन्द्र मिश्र। तिवारी शिवमूर्तिः दन्तच्छिद्रेषु संसक्तान् अन्नकणान् आढकीशिकया अपसार्य गण्डूसजलैः मुखं प्रक्षाल्य मौञ्जीं खट्वां तलिच्छकावृतां साल्मलितूलोपधानां गत्वा अधिशिष्ये अवसरं निभाल्य निहालोपि तच्चरणौ संवाहयितुं, निहालः तस्य पुत्रः वर्तते, निहालोपि तच्चरणौ संवाहयितुम् उपचक्रमे। निहालस्वसा तावदेव ताम्बूलबिटिकाम् उपादाय श्वशुर समीपम उपाजगाम इति पोतविहगौ या कथा अस्ति तस्य तत्र एतादृशी स्वाभाविकी भाषा वर्तते। अभिराज राजेन्द्र मिश्रस्य भाषायां स्वभावोक्तिः अतीव अतितरां शोभते। एवमेव एका या महानगरी कथा अस्ति, तत्र जनैः अवश्य सोढव्या या दुर्दशा अस्ति, तस्याः दुर्दशायाः अपि अतीव स्वाभाविकं चित्रणं लभ्यते। प्रातः काले गन्त्री प्रकोष्ठस्योभयोः प्रान्तभागयोः महान् यात्रिसम्मर्दः पुञ्जीभूतः। द्वित्रास्तु शौचालय कपाटं संस्पृश्य आगन्तुकान् स्वप्रथम प्रवेशाधिकारं सूचयन्तः इव स्थिताः। द्वित्राः धूमवर्तिकया लघु जलधर शकलं विरचयन्तः। द्वित्राः दन्ताधरावकाशे तमालचूर्णं निगृह्य स्वशङ्कुमुखतया अन्येभ्यः प्राक् प्रवेशनावसरं याचमानाः इव यत्र तत्र स्थिताः आसन्। एतादृशी स्थितिः यदा वयं जनरल बोगी यदुच्यते, रेलवे लौहपथगन्त्र्याः, तत्र जनरल बोगी मध्ये एतादृशं दृश्यं वस्तुतः अस्माभिः दृश्यते। तस्य वर्णनम् अभिराज राजेन्द्र मिश्रः अतीव नैपुण्येन स्वाभाविकरीत्या करोति। अस्य कथासु परिसंख्यायाः अपि चमत्कारः चित्तं चमत्करोति। यथा बाणभट्टस्य कादम्बर्यां परिसंख्यायाः चमत्कारः, तद्वत् क्वचिदत्रापि दृष्टिपथम् आयाति कथानिकासु लघुकथासु। प्रशासति तस्मिन् महाविक्रमशालिनी भूभुजि असत्यं नर्मवाक्येषु वा स्त्रीषु वा, भयं राजदण्डेषु वा धर्माचरणेषु वा, आसक्तिः पुत्रकलत्रादिषु वा देवतासु वा, रतिः स्वप्रमदासु वा परोपकरणेषु वा, पराक्रमः कर्तव्य निर्वहणेषु वा समरांगणेषु वा परिनिष्ठित आसीत् इति महेन्द्र विक्रम राज्ञः रांगडा इति कथायां यदा सः वर्णनं करोति, तदा रांगडा कथायाम् एतत् सर्वं वर्णयति। नारीणां सौन्दर्यवर्णन काले कवेः लेखनी सदा मुखरा भवति। सा अनंगकेलिकरंबिता रिदंसि युवजन स्वप्न सुंदरी वसंतोपगम रसाल किशलयताम्राधरा कंबुग्रीवा कपोत हस्तनयना पिंडकी पदगतिर्मितभाषिणी। एतादृश उपमानानि अथवा एतादृश वर्णनेन सह स्त्रीणां वर्णनं करोति। चंचा कथायाः एतत् उद्धरणं मया अत्र उपस्थापितम्। भारतीय ग्रामीणानां
जीवन वर्णनेपि कवेः सहात्मभावः अभिव्यच्यते। सः क्वचित् उत्तर भारते प्रसिद्धा या कजरी, कजरी इति रक्षा श्रावण मासे पूर्णिमायां तिथौ अस्माकं कजरी भवति। तो कजरी गीतिः अपि वर्तते, संस्कृतेपि कजरी गीतानां सः निर्माणं करोति कृतवान् अस्ति। तो सः क्वचित् कजरी, क्वचित् हरतालिका इति भाद्रपद मासस्य शुक्लपक्षस्य या तृतीया भवति तदा हरतालिका व्रतम् अस्माकं क्षेत्रे भवति, जन्माष्टमी भवति, रामनवमी भवति। तो तेषां सर्वासां व्रतानां कथं ग्रामे व्यवहारः भवति, कथम् आचरणं जनैः क्रियते इति सर्वम् अतीव स्वाभाविकतया सः वर्णयति। तस्य भाषा तदानीं तादृशी एव भवति। कजरी वर्णन काले तादृशं हरतालिका व्रतं वस्तुतः स्त्रीणां कृते भवति। तदा तस्मिन् दिने स्त्रियः समूह एकत्रीभूय कुत्रचित् तडागे नद्यां वा स्नानं विधाय भगवतः शिवस्य आराधनां कुर्वन्ति। अथ च तत्र यानि गीतानि गायन्ति तासां वर्णनम् अभिराज राजेन्द्र मिश्रः अत्र बहुत्र करोति। तेषां उपमाः उत्प्रेक्षाश्च अतीव मनोहारिण्यः सन्ति। यथा धर्मोदयन देवः समुद्गिरधूम इव, नवीन धर्मोदयन देवः समुद्गिरधूम इव ज्वालामुख भूधरो मुषित इव खलीकृत इव सर्वजन समक्षम नक्रत इव क्षणं मूढ़ इव अवतस्थे इति रांगणा कथायाम् अयं स्थापयति। तथैव यथा विशालकांतारे नदी तारापथे निहारिका पर्वत शिखरे हिमानी भवने बलभी नयन युगले वा कनीनिका परमां विच्छित्तिम आवहते तथैव नगरे मकर रथ्या इति एतादृशी तस्य वाक्य संरचना अस्ति। एतस्य भाषा एतादृशी तत्र वर्तते। अन्यत्र न्यासरक्षा इति कथाया अस्ति। तत्र शरदिन्दु वदनस्यास्य बालकस्य कृष्णमेष शावक कुंचित चिकुर राशिरिव शीर्ष चिकुर राशिः निमीलित शंकुमुख सुक्त युगलीव नयन युगली हय्यंगमीन संहतिरिव कपोलपाली एवं वर्णयति कस्यचित् बालकस्य सौंदर्यम्। एवमेव मरुन्यग्रोधः इति या कथा वर्तते। तत्रापि क्षणेनैकेन 20 संख्याकं कुटुंबं निर्जनं विदधता प्लेगाख्य रोगेण, प्लेग इति एकं कश्चन रोग विशेषः भवति। प्लेगाख्य रोगेण जनितो हाहाकारः कस्य मनो न द्रावयति। एवं तत्र मरुन्यग्रोध इति कथायां वर्णितमस्ति। रसप्रधान स्थलेषु शैव शैली संश्लेष विहीना प्रसाद गुणमयी च संजायते यथा बाणभट्टः सखे पुंडरीक नैतदनुरूपं भवतः क्षुद्रजन क्षुण्ण एष मार्गः तथैव कथासु एतासु अनेकत्र बाणभट्टायते अभिराज राजेन्द्र मिश्रः। अहम् एकम् उदाहरणं पठामि। राजमणे मित्रमसि बंधुरसि बाल सहाय सहाध्यायसि कन्यायाश्च मम ससुरो भविष्यन् असि अन्यत्र दुग्धम दग्धम आर्जवम गतम गौरवम विलुलितम वैभवम विनष्टो विश्वासः कलंकितोनुरागः जितम पंचसरेण इति कुक्की कथायाम् एवम् अस्ति। वस्तुतः अभिराज राजेन्द्र मिश्रः अस्माकं यः कोऽपि भवतु लोक भाषया सह प्रभाविता भवत्येव। तस्य अद्यतनं यद् वातावरणम् अस्ति यस्मिन् वातावरणे सः जीवति तस्य प्रभावः तु तस्य भाषायां तस्य व्यक्तित्वे भवत्येव। अतः अभिराज राजेन्द्र मिश्रस्य एतत् राष्ट्रभाषायाम् अथवा लोकभाषायां प्रचलिताः याः लोकोक्तयः सन्ति तासां सः संस्कृतीकरणम् अतीव चातुर्येण करोति। अहं हिंदी भाषायां वयम् अतीव कदाचित् वदामः भाड़ में जाए, भाड़ इति भ्राष्ट्रं यद् भवति। राजेन्द्र मिश्रः वदति भ्राष्ट्रे गच्छतु
तवोष्णम शीतलम वा कुलदीपकः इति कथायां भ्राष्ट्रे गच्छतु तवोष्णम शीतलम वा भ्राष्ट्र मुखम गच्छ इति कुक्की कथायां भ्राष्ट्रे गच्छतु तव समाधानम इति चंचा कथायां अविद्यमाने वेणुदंडे वेणुरपि नोधमास्यति। न बांस रहेगा न बांसुरी, न बांस रहेगा न रहेगा बांस, न बजेगी बांसुरी इति हिंदी भाषायाम् अस्ति। अधमर्णा इति कथायां सः वदति अविद्यमाने वेणुदंडे वेणुरपि नोधमास्यति। अन्यत्र भूमौ स्थित्वा हिमांशु परिरंभा कांक्षा न जातु करणीया। भूमौ स्थित्वा हिमांशु परिरंभा कांक्षा चंद्रग्रहणस्य इच्छा कदापि अस्माभिः न करणीया। तो तदा सा एवं वदति। नयन पुतरिया इत्यपि अतीव प्रियः यः जनः भवति तस्य कृते वदन्ति अयम् अस्माकम् अक्षणोः पुत्तलिका अस्ति। सा वदति नयन पुत्तलिका कल्पः चित्रपर्णी इति कथा अस्ति। तत्र विवाहः सामान्यः न भवति। वस्तुतः तत्र बहुकरणीयं भवति। पुनः सप्त जन्मनां बन्धनं भवति। अस्माकं तु अयज्ञो वा एष अपत्नीकः इति श्रुतिवचनं वर्तते। तत् सा वदति परिणयोऽयं न पुत्तलिका क्रीडनम्। अयं विवाहः पुत्तलिका क्रीडनं नास्ति। वस्तुतः अस्य कृते बहु किमपि करणीयं भवति, बहु विचारणीयं भवति। तो एतादृशं सः कल्पयति। एवमेव तन्मुख भञ्जनार्थम् असौ सद्य एवोद्यतो बभूव इति। तन्मुख भञ्जनार्थम् अर्थात तस्य मुख भञ्जनार्थं तस्य मुखं त्रोटयितुम् अयं तत्परः जातः इत्यस्य एवं लोकोक्ति माध्यमेन सः स्थापयति। सारमेयम् इमं मध्ये न्यायालयं नग्नं करिष्यामि येन न जीवितुं न मर्तुं शक्नुयात्। अमुम सारमेयम् अर्थात शुनकम् अहम तादृशी न्यायालये तथा नग्नं करिष्यामि यत् तथा नग्नं करिष्यामि येन अयं न तु जीवितं शक्ष्यति न वा मर्तुं शक्ष्यति। एतदपि वाक्यम् अस्य वर्तते। शीर्षे एको बालः तेव नावशिष्टे भवति। अस्माकं हिंदी भाषायां उच्यते तेरी ऐसी दुर्दशा करूंगा कि सिर में एक भी बाल नहीं बचेगा। तदेव शीर्षे एको बालः एकोपि बालः ते नावशिष्टो भविष्यति। एवं कदाचित् वज्रपात इव तव ग्रहोपरि पतिष्यामि। कदाचित् वज्रपात इव तव ग्रहोपरि पतिष्यामि। एतदपि हिंदी भाषायाः प्रभावः अत्र अस्ति। पत्नी सनिदसेव शिरसि आरूढ़ा इत्यपि पोत विहगौ इत्यत्र। कृष्णमुखी कुवीर्य जातेयं केन संबंधेन त्वया सह संबंधः इति पोत विहगौ कथायां वर्तते। कज्जलावलिप्तं मम मुखं जातं तवानेन कर्मणा। तव अनेन कर्मणा मम मुखं कज्जलावलिप्तं यु जातम् अस्ति। मार्जारक पुत्रक अधिवक्तुः पुत्रस्त्वं। स्वार्थं साधयितुं गर्धममपि तातपादमाख्याहि। स्वार्थ सिद्धि के लिए गधे को भी मामा कहना पड़ता है, पिता कहना पड़ता है। तो स्वार्थम साधयितुं गर्दमं पीतात पादम आख्याहि। एतादृश प्रयोगः अभिराज राजेन्द्र मिश्रस्य चित्रपर्णी कथायाम् अस्ति। कियन्ता एव प्राध्यापक पुच्छाः मयावलोकिताः इति चंचा कथायाम् अस्ति। अलम तिलम तालीकृत्य तिलम ताली न करोतु इति हिंदी भाषायां प्रयोगः वर्तते। तो अलम तिलम ताली कृत्य इति अभिराज राजेन्द्र मिश्रः प्रयुनक्ति। तथैव जलम निजाधार तलम स्वयमेव मार्गयति इति सिंहसारी कथायां वर्तते। कांतारे नर्तितो मयूरः केन दृष्टः। जंगल में मोर नाचा किसने देखा इति हिंदी भाषायाम् अस्ति। तदेव अत्र कांतारे नर्तितो मयूरः केन दृष्टः इति प्रयोगः वर्तते। प्रेम्णि का प्रमाण मीमांसा। प्रेम्णि प्रमाण मीमांसा भवति। प्रेम्णि किं प्रमाणं न किमपि प्रमाणं भवति इति एकचक्रः इति कथायां तस्य प्रयोगः अस्ति। परिणीता भार्या
महुल्याश्चरण प्रक्षालन समतापि समतामपि न विभर्ति। या परिणीता भार्या अस्ति तस्याः महुली नाम्नी अस्ति तस्य तस्याः चरण प्रक्षालनमपि यदि भवान् करोति तर्हि किमपि पापं नास्ति इति सः वदति। प्रतिशाखं त्वं प्रतिपत्रं चाहम, हिंदी भाषायाम् अतीव प्रसिद्धं वाक्यम् अस्ति, तुम डाल डाल तो मैं पात पात। तो सः वदति प्रतिशाखं त्वं प्रतिपत्रं चाहम इति अस्ति। किं प्रमत्त सुनीव बुक्कसि इत्यपि मार्जार्याः कंठे घंटिकां को बध्नातु, अहमस्मि ते चरणधूलिः समेषां माता मही जातासि, मन्ये कपाले स्याः गोमयमेव अस्याः मस्तिष्के गोमयम् एव पूरितं वर्तते इति हिंदी भाषायां कश्चन प्रयोगः वर्तते। तस्य संस्कृतीकरणम् अयं करोति। शिरस्सु पादान् निधाय पलायिताः एवं यस्मिन् देशे ईदृशः समाजः तत्र कीदृशो न्यायो भविष्यति। दग्ध मुखो बालकः दुग्ध मुखो बालकः दुग्धमुहा बच्चा इति सुख सहित प्रक्षिकायाम अस्ति। नवीनतम अनुत्थाप्यैव विकृतं क्षीरम् इत्यपि प्रयोगः जिजीविषा इति कथायां वर्तते। मत्पादयोः पक्षायुः संवृत्ताः सिक्तापनोदनं विना कुतो जलदर्शनम्, त्वं तु प्रतिक्षणं श्रृंगे मृत्तिकामुपलेप्य युद्धार्थं बद्ध परिकरा दृश्यते, स्नाहि दुग्धेन फलपुत्रेण। अस्माकं हिंदी भाषायां दूधो नहाओ पूतो फलो इति अस्ति, तस्नाहि दुग्धेन फलपुत्रेण इति पुनर्नवा कथायाम् एतादृशः प्रयोगः वर्तते। शृणु कर्णद्वयं समुद्घाट्य रमणी रूपं रमणीं न मोहयति, ना मोहन नारी नारी के रूपा इति तुलसीदासः वदति। तस्यैव अनुवाद रूपेण रमणी रूपं रमणीं न मोहयति, रिक्तं चणकं सान्द्रं नदति इति हिंदी भाषायाम् एकः प्रयोगः अस्ति। थोथा चना भजे भजे घना तस्य प्रयोगः अत्र रिक्तं चणकं सान्द्रं नदति। त्वयैव व्याघ्रीक्रियते विडालीयम्, एतादृश भग्न पंजरः अत्र वर्तते। एतादृश प्रयोगाः हिंदी भाषायां ये प्रसिद्धाः सन्ति, तादृशाः प्रयोगाः अत्र कृताः सन्ति। न केवलं हिंदी भाषायाः अपितु आंग्ल भाषायामपि ये प्रयोगाः सन्ति, तेषामपि संस्कृतीकरणम् अत्र स्वभाव बोधार्थं कविना कृतं वर्तते। यथा नथिंग इज अनफेयर इन लव एंड वार, तत्र प्रेम युद्धे च सर्वं युक्तियुक्तम्। नथिंग इज अनफेयर इन लव एंड गैम्बलिंग सिंहसारी इति कथायां द्यूते प्रणये च सर्वम् एव युक्तियुक्तं भवति। एतादृशानि वाक्यानि आंग्लभाषादिषु प्रसिद्धानि अत्र प्रयुक्तानि सन्ति। तथैव यथा अभिज्ञान शाकुन्तले हृदय मोत्ताम्य इति वदति शकुन्तला, तथैव अत्र राजेंद्र मिश्रस्य एकचक्र कथायां भवतु अलमुत्ताम्य इति प्रयोगः वर्तते, माने पूर्व कवीनां प्रभावः अत्र अस्ति। शाकुन्तले परिहास विजल्पितं सखे परमार्थेन न गृह्यतां वचः, अत्र एकचक्र कथायां परिहास विजल्पितम् एतत् इति प्रयोगः वर्तते। तथैव पोत विहगौ इति कथायामपि महुली तदासीत् परिहास विजल्पितम् इति नायकः वदति एवमेव शाकुन्तले सखे चिन्तय तावत् केनापदेशेन पुनराश्रमं गच्छामः, अत्र केन व्यपदेशेन आश्रमपदं गच्छेयम् इत्यासीन् ममापि संभावना विधुरा दौष्यन्ति स्थितिः इति एकचक्र कथायां अभिराज राजेंद्र मिश्रः प्रयोगं करोति। तथैव शाकुन्तले अस्ति किमिति जो समास्यते भवता, तो रांगडा कथायां मत प्रश्नम अप्रतिवचनीकृत्य कथं जो समास्यते भवता इति रांगडा कथायाम् अस्ति। तथैव जिजीविषा कथायामपि किमिति जो समास्यते इति वर्तते। शाकुन्तले मय्येव विस्मरण दारुण चित्तवृत्तौ
इत्यादि प्रयोगः प्राप्यते। तो कुक्की कथायां सोयं विस्मरण दारुण चित्त वृत्तिर्दुष्यन्तः कुक्याः इति प्रयोगः वर्तते। शाकुन्तले काममिदानीं स कामः इदानीं स कामो भवतु इति प्रयोगः अस्ति। पुनः तत्र अभिराज राजेन्द्र मिश्रस्य कथायां देवी पट्टमहिषी सकामेदानीं भव इति प्रयोगः अस्ति। शाकुन्तले अयं तावत् प्रथमं पिबतु इति अनुकंपिना उपच्छन्दित उदकेन इति प्रयोगः अस्ति। तत्र सुख सहित प्रक्षिकायां अभिराज राजेन्द्र मिश्रा वदति तर्हि कथं माम उपछन्दितवान् असि इति। शाकुन्तले कालस्त्वां कः कालस्त्वाम् अन्वेषयामि इति विदूषकः वदति। अत्र कः कालस्त्वाम् अन्वेषयामि इति सुख सहित प्रक्षिकायां वर्तते। एवं बहवः प्रयोगाः कालिदासीयाः ये सन्ति अथवा पूर्व कवीनां ये प्रयोगाः अतीव प्रसिद्धाः सन्ति, येषां प्रयोगेण भाषा समृद्धा भवति। अथ च येषां प्रयोगेण सहृदयाः चमत्कृताः भवन्ति, तेषां प्रयोगः अभिराज राजेन्द्र मिश्रा स्वकथानिकासु करोति। एते वस्तुतः विचार्य न क्रियन्ते, स्वयमेव एते आयान्ति। अतः बहुत्र एवं अस्ति। यथा नूनम् अनार्यमाचरितम् इति शाकुन्तले अस्ति। किमर्थम् अनार्यमाचरितं विधात्रा इति अभिराज राजेन्द्रस्य प्रयोगः वर्तते। राम उत्तर रामचरिते अनिर्भिन्नो गभीरत्वात् अंतर्गूढ़ घन व्यथा पुटपाक प्रतीकाशो रामस्य करुणो रसः इति अस्ति। कुक्की कथायां पुटपाक प्रतीकाशो ददाहांतर दाहे नैव इति कुक्की कथायाम् अभिराज राजेन्द्र मिश्रा प्रयोगं करोति। यथा किरातार्जुनीये तथापि वक्तुं व्यवसायन्ति मां निरस्तनारी समया दुराधया इति प्रयोगः, तथैव रांगडा इति कथायां निरस्तनारी समया कापालिक धर्म निरतेयम् इति प्रयोगः वर्तते। यथा भासस्य स्वप्नवासो दत्ते चक्रार पंक्तिरिव गच्छति भाग्य पंक्ति इति अस्ति, तथैव अत्र चक्रार पंक्ति दिवसा कदाचित् उच्चैरारुरोह कदाचित् च नीचैरवतस्थे। स्वप्नवासो दत्ते रज्जुच्छेदे के घटम धारयन्ति भग्नायां रज्जौ के घटम धारयन्ति इति अभिराज राजेन्द्र मिश्रा। अमरुक शतके सतत रुदितोच्छून नयना तथैव पुनर्नवायाः संकल्पे सतत रुदितोच्छून नयना। कालिदासा रघुवंशे स्थिता स्थितामुच्चलितः प्रयातां द्वितीय सर्गे निषेधु सीमासन बंध धीरः इति जलाभिलाषी जलमाददानां छायेवतां भूपतिरन्वगच्छत् इति वर्तते। राजेन्द्र मिश्रः यस्मिन् यस्मिन् कच्छे गच्छामि तत्रैव सापि गच्छति, यदि भूमौ उपविशामि तर्हि निभृतं स्थिता मां प्रतीक्षते, समुत्थाय प्रचलति मयि सापि प्रचलति, यदि मम क्रोधं नैष्ठुर्यं विद्वेषं प्रणयाद्य प्रदर्शनं च सर्वथा वधूय सा छायेव माम अन्वगच्छत् इति अभिराज राजेन्द्र मिश्रा करोति प्रयोगम। तो एवं अभिराज राजेन्द्र मिश्रस्य यत् लघु कथा साहित्यं वर्तते तत् नूतनमपि अस्ति, किन्तु तत्र अस्माकं या प्राचीना परंपरा वर्तते, प्राचीन परंपरायाः कवीनां यः प्रभावः अस्ति तत् पदे पदे अनुस्यूतः अस्ति। तेन किं भवति, अस्माकं यः अभिनवः भावबोधः वर्तते तेन प्रेरिता या कथा अस्ति सा यदा प्राचीनेन भावबोधेन मिश्री भवति तदा किमपि अपूर्वं सौन्दर्यं तत्र आयाति। अस्माकं ये सहृदयाः भवन्ति ते तत्र आधिक्येन आनन्दम् अनुभवन्तः भवन्ति। तो एवं राजेन्द्र मिश्रेण गद्य रचनायाः अथ च लघु कथा रचनायाः कश्चन नूतनः मानदण्डः निर्धारितः वर्तते। अद्य वयम् अतीव व्यापृताः भवामः, अस्माकम् अध्ययनस्य कालः न भवति, अतः लघु कथा नाम्ना चित्रपर्णी तस्य 2 कथात्मिका एका कथा संकलना अस्ति। तत्र भवन्तः पश्यन्तु यत्
सामाजिक विषयान् आश्रित्य सा कथं कथं लघु लघु कथानां संकलनं कृतवान् अस्ति, प्रणयनं कृतवान् अस्ति, अथ च शास्त्राणां संरचने तस्य अविराज यशोभूषणम् इति काव्यशास्त्रीय ग्रन्थः तु वर्तते एव। महाकाव्यानि तु सन्त्येव, गजल गीतिकाः तु सन्त्येव, एकाङ्कीनाम् एकाङ्कीषु अपि तस्य विषय वैविध्यम् अस्त्येव, किन्तु तस्य लघुकथाः वस्तुतः संस्कृत साहित्यस्य अतीव रत्नभूताः सम्पत्तयः सन्ति। अत्र वस्तुतः समीक्षणस्य कश्चन अवकाशः वर्तते। अस्माभिः एतेषाम् अध्ययनम्, एतेषां समीक्षणम्, एतेषां पुनः पुनः आलोचनं करणीयम्। अहं चिन्तयामि अयं मम कालः संजातः, अतः एतदेव उक्त्वा वस्तुतः केरल विश्वविद्यालयस्य संस्कृत विभागं प्रति स्वीयम् आधमर्ण्यं विनिवेद्य, अस्माकं ये मित्रमणयः सन्ति, केपी केशवन महोदयाः, तेपि दृष्टिपथम् आयान्ति, तेषां कृते स्वीयं प्रणतिततिं विनिवेद्य, ये संयोजकाः सन्ति, ये च अध्यक्षाः सन्ति, ये च श्रोतारः सन्ति, अस्माकं सुन्दरेश्वरन् महोदयाः सन्ति, तेषां सर्वेषां कृते आत्मानं कृतज्ञता भावं विनिवेद्य अहं विरमामि। वस्तुतः अविराज राजेन्द्र मिश्रः अस्माकं वयं सौभाग्यशालिनः यत् तस्मिन् काले वयं जीवामः यदा अविराज राजेन्द्र मिश्र सदृशः महाकविः भूमौ वर्तते। कदाचित् इतिहासे अस्माकं नाम भविष्यति। वयं पश्यामः कालिदासः यदा आसीत् तदा के आसन्, तो अस्माकं काले एतादृशः कालिदासः अस्ति। अस्माकं ये अतीव प्रसिद्धाः पंडिताः सन्ति, तेपि भूमौ वश्यां विलसन्ति। तस्मिन् काले वयं जीवामः। यथा अहं पूर्वमेव निवेदितवान् यत् केरले तु महती शास्त्र परंपरा वर्तते, महती काव्य परंपरा वर्तते, महती नाट्य परंपरा च वर्तते। अत्र अहं तु सर्वं साक्षात् कृतवान् अस्मि। एतादृशे महति विश्वविद्यालये यत्र महान्तः पंडिताः आसन्, तत्र वस्तुतः एतादृश आधुनिक संस्कृत साहित्यम् आश्रित्य एतत् व्याख्यानस्य समायोजनं वस्तुतः संस्कृत साहित्यस्य अस्माकं समेषां च समृद्धये नूनमेव भविष्यति। अतः पुनः पुनः धन्यवादैः सर्वेपि संयोजकवृन्दाः मया सभाज्यन्ते। पुनः पुनः सर्वे श्रोतारः धन्यवादैः सभाज्यन्ते। धन्यवादाः।